వాజినివతి దీనావిత్రియవతు గణేశాయ నమః సరస్వత్యై నమః శ్రీ గురుభ్యో నమః హరిః ఓం ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యవ ఉతోత ఋషవే నమః నమస్తే అస్తు ధన్వనే బాహుభ్యాముతతే నమః యాత ఇషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యాయాతవతయానో రుద్రమృడయా యాతే రుద్ర శివా తనూరఘోరా పాపకాశినీ తయానస్తనువాశంతమయా గిరిశంతాభిచాకశీలీ యామిషుం గిరిశంతహస్తే బిభర్ష్యస్తలే శివాంగిరిత్రతాం కురుమాహి కుంసీ పురుషైం జగత్ శివేన వచసా త్వా గిరిశాచ్చావధామసి యథా నః సర్వమిజ్జగత యక్ష్మభుం సుమనా అససత్ అద్య వోచదతి వక్తా ప్రథమో దైవ్యో భిషక్ అహీగశ్చ సర్వాంజంభయం సర్వా ఆశయాతు ధాన్యః అసౌ యస్తామ్రో అరుణ ఉత బభ్రుస్సు మంగళః యే చేమాగుం రుద్రా అభితో దిక్షుశ్రితా సహస్రశో వై షాగుంభేణ ధీమహే అసౌ యో వసర్పతి నీలగ్రీవో విలోహితః ఉతైనన్ గోపా అదృశన్నదృశన్నుదహార్యః ఉతైనం విశ్వాభూతాని సదృష్టో మృణయాతినః నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీడృషే పతో యే అస్య సత్వానో హంతేభ్యో కరం నమః ప్రముంచ ధన్వనస్త్వముభయోరాగ్నియోజ్యాం యాశ్చ తే హస్త ఇషవః పరాతా భగవో వప అవతత్యధనుస్త్వగుం సహస్రాక్షషతేషు ధే నిషీర్య శల్యానాం ముఖా శివో నః సుమనా భవ విజ్జన్ ధనుః కపర్దినో విశల్యో బాణవాగుం ఉత అనేషన్నస్యేషవ ఆభురస్య నిషంగతిః యాతే హేతిర్మీడుష్టమహస్తే బభూవతే ధనుః తయాస్మాన్ విశ్వతస్త్వమయక్ష్మయా పరిభుజ నమస్తే అస్వాయుధాయా నాతతాయ ధృష్ణవే ఉభాభ్యాముతతే నమో బాహుభ్యాంతవ ధన్వనే పరితే ధన్వనో హేతిరస్మాన్ వృణక్తు విశ్వతః అథోయ ఇషుధిస్తవారే అస్మన్నిదేహితం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః నమో హిరణ్యవాహవే సేనాన్యే దిశాంచ పతయే నమో నమో వృషేభ్యో హరికేశేభ్యః పశూనాం పతయే నమో నమః సస్పింజరాయ త్రిషీమతే పతీనాం పతయే నమో నమో బభ్రుషాయ వివ్యాధినేన్నానాం పతయే నమో నమో హరికేశాయోపవీదినే పుష్టానాం పతయే నమో నమో భవస్య హే జగతాం పతయే నమో నమో రుద్రాయాతతావినే క్షేత్రాణాం పతయే నమో నమః సూతాయా హంత్యాయ వనానాం పతయే నమో నమో రోహితాయ స్తపతయే వృక్షాణాం పతయే నమో నమో మంత్రిణే వాణిజాయ కక్షాణాం పతయే నమో నమో భువంతయే వారివ స్మృతాయ ఔషధీనాం పతయే నమో నమః ఉచ్చైర్ఘోషాయా క్రందయతే పత్నీనాం పతయే నమో నమః కృష్ణగీతాయ ధావతే సత్వనాం పతయే నమః నమః సహమానాయ నిర్వ్యాధిన ఆవ్యాధినీనాం
पतये नमो नमः ककुभाय निषङ्गिने सेनाना पतये नमो नमो निषङ्गिन शिशुधिमधे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिवागुंसद्भ्यो उष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चलद्भ्यः प्रकृन्दानां पतये नमो नमः उष्णीषिणे गिरिचराय गुरुञ्चानां पतये नमो नमः शिशुमद्भ्यो धन्वाविभ्यश्च भो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च भो नमो नमः आसीनेभ्यश्च यानेभ्यश्च भो नमो नमः स्वपद्भ्यो चाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्य सभापतिभ्यश्च भो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च भो नमः नमः आव्याजिनीभ्यो विविद्यन्तेभ्यश्च भो नमो नमः उगणाभ्यस्तृगुंहतीभ्यश्च भो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रतिभ्यो रतेभ्यश्च भो नमो नमो रतेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्माणे भ्यश्च भो नमो नमः कुञ्जिष्ठेभ्यो निषादेभ्यश्च भो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च भो नमो नमो मृगयुभ्यश्वनिभ्यश्च भो नमो नमः श्वभ्यश्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वये च नमो अग्रियाय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावभिन्दते च नमो वर्णिने च वरुतिने च नमो भिल्लिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च
वैषन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमः ईन्द्रियाय च तप्याय च नमो वाक्याय च येष्मियाय च नमो वास्तव्याय च वासुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च पूर्व्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शक्त्याय च पेण्याय च नमः सिकत्याय च प्रभाख्याय च नमः हिरण्याय चक्रपत्याय च नमः किगुंशिराय चक्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णषद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्रिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्भकेभ्यो नमः आमीभकेभ्यः द्रापे अन्धसरस्वते दरिद्रनीललोहिता एषां पुरुषाणाम् एषां पशूनां मादे मारोमो एषां किञ्चनामत् या ते रुद्रशिवा तनु शिवा विश्वाहवेशजी शिवा रुद्रस्य भेषजीतया नो मृगजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयवीराय प्रपरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयवीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय जे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मान उक्षन्तमुदमानं उक्षितम् मानोवतीः पितरं मोद मातरं प्रियामानस्तनुः रुद्ररीरिषः मानस्तोकेतन ये मान आयुष्मानो गोष्मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदेर्हविष्मन्तो नमसा विधेमते आराते गोघ्न उदपूरुषग्ने क्षयद्वीराय सुन्नमस्येते अस्तु रक्षा च नो अदि च देव गृह्यता च न शर्म यच्च द्विवर्हा स्तुहि श्रुतं गर्तसधं युवानं मृगन्न भीममुपहद्मुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्व परिक्वेशस्य दुर्मतिरघायोः अवस्थिरामकवध्यश्च विश्वमीर्वस्तोकाय तनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्विताय कृत्रिं वसान आचर पिनाकं बिभ्रदागरि विकिरित विलोहित नमस्ते अस्मु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तुताः
सहस्राणि सहस्रता बाहुस्तव हेतयः तासामीशानो भगवः पराशीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूयाम् तेषाम् सहस्रयोजने वधन्वाणि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्डा शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठादिव गुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां पथि रक्षय ऐलवृतायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः यः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिव्येषामन्नं वातो वर्षभिषभस्तेभ्यो दश प्राचेर्दश दक्षिणादश प्रतीचेर्दशोदीचेर्दशोर्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यद्विष्णो यश्च नो वेष्टितं वोजम्भे ददामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तरः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्णु हि यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमोभिर्देवमसुरन्धुवस्य अयं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वदे एष चोऽयं शिवाभिमर्शनः ॐ शांति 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 ही ओम अग्ना विष्णु सजोष सेमा वर्धन्तु मांगिरह द्युम्नैर्वाजे भिरागतं वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे नीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तैश्च आधीतैश्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रैश्च मे दक्षश्च मे बलैश्च ओजश्च मे सहश्च आयुश्च मे जराश्च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे पुरुषि च मे शरीराणि च मे ज्येष्ठं च आधिपत्यं च मे मनुश्च मे भामश्च मे वश्च मे वश्च मे देवा च मे महिमा च मे महिमा च मे प्रतिमा च मे वश्मा च मे प्राभूया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्रिश्च मे क्रीडा च मे मोदश्च मे
पञ्चमे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुभतं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे शञ्चमे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे पदश्च मे द्रविणं च मे यन्ता च मे भर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संवित्च मे ज्ञात्रं च मे सोऽश्च मे रसोऽश्च मे श्रियं च जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊच्च मे सुकृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे ऋषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे च मे शुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मेणवश्च मे श्यामाकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सितताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे प्रकुश्च मे श्यामं च मे लोहं च मे निश्चम आपश्च मे वीरुदश्च औषधयश्च मे कृष्णपक्षं च मे वृष्णपक्षं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मेमश्च मतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे उषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्रीणौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अनुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपतिश्च म उपागुंशुश्च मे दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च म आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे त्रिग्राह्य ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुधीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे
इदमश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे श्रुतश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरवाश्च मे ऋषभणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतवृच्च आधवनीयश्च आमीढ्रञ्च मे हविधानञ्च मे गृहाश्च मे सदश्च मे पुरोराशाश्च मे पचताश्च मे वृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरि अङ्गुलयोदिशश्च मे यज्ञेन कल्पं तामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयो दृष्ट्या बृहत्रतन्तरे च मे यज्ञेन कल्पेता गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्व्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म वृषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ध्यानो यज्ञेन कल्पताय चक्षुर्यज्ञेन कल्पताम् श्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताय यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षोडश मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाचश्च प्रसवश्चापि चश्च क्रतुश्च सुवश्च मूर्धाश्च व्यश्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च शान्ति शान्ति शान्तिः ॐ यदक्षरपरभृष्टं मात्राहीनं तु यद् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वसाईश्वर अपराधसहस्राणि क्रियन्ते हर्षं मया दासोऽयमिति मां मत्वा क्षमस्वसाईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्रीसाईश्वरार्पणमस्तु स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीमहिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः।
गजाननम् भूतगणादि सेवितम् कपित्तजम्बो फलसा भक्षितम् उमासुतम् शोकविनाशकारणम् नमामि विघ्नेश्वर पादपङ्कजम् नमामि विघ्नेश्वर पादपङ्कजम् सुन्दर विनायका हर साई गजानन ईश्वरी नंदन पति गजानन ईश्वरी नंदन पति गजानन जय जय गणेश जय श्री गणेश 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 बोलो जय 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 गणेश जय श्री गणेश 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 जय जय गणेश जय श्री गणेश
Bye.
सिंहवाहिनी साई नारायण सिंहवाहिनी साई नारायण महेश्वरी दुर्गा भवानी साई राम कहो श्याम कहो घन श्याम कहो राम कहो साई राम कहो श्याम कहो घन श्याम कहो राम कहो साई राम कहो श्याम कहो घन श्याम कहो राम कहो साई राम कहो श्याम कहो घन श्याम कहो यीशु कहो जोराश कहो एक विदाता साई कहो Oh,
मंदिर में कभी मस्जिद में कभी मस्जिद में अपना हृदय में साईं भगवान अपना हृदय में साईं भगवान राम कहो साईं राम कहो श्याम कहो घन श्याम कहो साईं राम कहो श्याम कहो घन श्याम कहो
Oh,
सियावर रामचंद्र की परतीपुरी साई नाथ की पवन सुत हनुमान की जय पवन सुत हनुमान की जय सियापति रामचंद्र की जय सियापति रामचंद्र की जय पवन सुत हनुमान की जय पराक्रम परतीपुरी साई नाथ की जय पवन सुत हनुमान की जय सियापति रामचंद्र की जय सियापति रामचंद्र की जय पवन सुत हनुमान की जय पराक्रम आंजनेय की जय पराक्रम आंजनेय की जय पराक्रम परतीपुरी साई नाथ की जय परतीपुरी साई नाथ की जय पवन सुत हनुमान कृष्ण कृष्ण गोविंद कृष्ण गोपाल बाल कृष्ण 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 नंद नंदन भक्त चंदन गाणलोल कृष्ण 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 गोविंद कृष्ण गोपाल बाल कृष्ण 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 गोविंद कृष्ण गोपाल बाल कृष्ण नंद नंदन भक्त चंदन गाणलोल कृष्ण नंद नंदन भक्त चंदन गाणलोल कृष्ण
ಯಾದವ ಕೃಷ್ಣ ಯಶೋಧ ಕೃಷ್ಣ ಸತ್ಯ ಸಾಯಿ ಕೃಷ್ಣ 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 ಕೃಷ್ಣ ಗೋವಿಂದ ಕೃಷ್ಣ ಗೋಪಾಲ ಬಾಲ ಕೃಷ್ಣ ಕೃಷ್ಣ ಮುರಾರಿ ಭವ ಭಯಹಾರಿ ಹೇ ಗಿರಿಧಾರಿ ಗೋಪಾ ಕೃಷ್ಣ ಮುರಾರಿ ಭವ ಭಯಹಾರಿ ಹೇ ಗಿರಿಧಾರಿ ಗೋಪಾ ಕೃಷ್ಣ ಮುರಾರಿ ಭವ ಭಯಹಾರಿ ಹೇ ಗಿರಿಧಾರಿ ಗೋಪಾ ಮಾ
असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्यो My humble pranams and salutations at the divine lotus feet of Bhagwan Shri Sathya Sai Baba. Respected elders, loving sisters and brothers, Om Shri Sai Ram. As Sai devotees, we all strongly feel that there is no place on earth like Prashanthi Nilayam, especially and truly when our Swami walked amongst his aspirants. But just like Swami tried to wean us off during his lifetime from his physical bodily appearance and make us focus on our inner spiritual reality, I must confess my attendance at the Sri Sathya Sai International Organization Conference in Riverside, California, United States of America, was definitely my next stage journey to understanding that Swami is everywhere and that Prashanthi Nilayam is truly in our hearts. Also, it is now very clear that we can satsang. Welcome and enjoy our omnipresent Lord in any part of the globe. This conference took place in the beautiful Sai Prema Nilayam. Dear devotees, you understand immediately where there is love, there is Sai. Upon my arrival, I could feel the warmth of Sai's love and an overwhelming sense of peace. This Nilayam was once a former meeting place of the Church of Jesus Christ of Latter-day Saints. It now not only has the main hall with an enshrined altar of our Shirdi Sai Baba and our Bhagwan Sri Sathya Sai Baba, but you immediately feel this divine energy permeating in the hallowed hallways and everywhere throughout this majestic building. Nestled in the middle of a quiet town, far from the restless energy of Los Angeles, this Nilayam is accessible to most of Southern California, and it is an ideal retreat from worldly distractions. With room to seat almost 700 persons, and with several smaller rooms for service projects, spiritual gatherings, and Sai spiritual education classes, this is now home to local, regional, national, and international Sai gatherings. Sai Prema Nilayam is destined to host numerous global and interfaith events to spread Bhagwan Sri Sathya Sai Baba's message of spirituality, selfless service, and promote the practice of the five fundamental human values in the years to come. Its sprawling 6.7 acres will be fertile ground for vegetable farms and Go Green initiatives, which have already begun. Getting back to the conference itself, the local teams went into top gear in preparing for this August event. The altar team, and here I must say the altar was breathtaking beyond words and so ethereal.
The food team, they prepared sumptuous breakfast, lunch and supper daily. The logistics and transportation team were on top of their game. And of course, the professional conference team all worked tirelessly for months and weeks to deliver a world-class conference. I arrived on the 19th of April this year, and the conference commenced on the morning of the 20th of April, culminating with the sacred Aradhana Mahatsavam celebration on the 24th of April 2023. There were about 700 registered delegates from all across the United States of America, with 33 participating representative countries that hoisted their national flags from around the globe. The international delegates attending came from all parts of the 114 countries that are currently affiliated to the Sri Satya Sai International Organization. As the delegates arrived, you could palpably feel the love energy, Swami's divine energy, so enchanting and omnipresent, and a very special ethereal peace filling this space. I'm not sure if I'm doing justice in trying to capture the true essence of this conference in America. For me, it reminded me and felt every bit being with Swami in the abode of peace. The interfaith component at the start of the conference set the tone. The interactive panel discussions and breakaway sessions gave delegates a meaningful impact on the true essence of Swami's teachings, bearing in mind the theme of the conference was love and service. Personally, I have returned truly and fully energized and understand fully the importance of Swami's sacred organization. Not a minute was lost on any negativity. The work and the role of the Sri Satya Sai International Organization will continue to play in the global space and is totally in sync with Swami's teaching and has never ever once deviated from the legacy Swami bestowed upon his devotees. I hope I have given our devotees tonight an overview of the impact I experienced being present at this amazing conference. Many of our international speakers from other countries are so supportive of the wonderful work being done by our dedicated young adults and leaders in South Africa that they have agreed to share experiences with us online in the months to come and through our various forthcoming projects. I bring back pure love, pure Sai love, and divine inspiration. May everyone enjoy Swami's richest blessings and stay safe and happy always. Jai Sai Ram. Thank you.
विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्। ॐ साईश्वराय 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 विद्महे
सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात्।